प्रिय भक्तों विष्णु जी के मंत्र में बहुत ज़्यादा चमत्कार होता है मुझे सबसे ज्यादा लाभ भगवान विष्णु के मंत्र से होता है क्योंकि ब्रह्मांड के रहस्यमय मंत्र में कुछ ज्यादा ही प्रभाव और चमत्कार होता तथा यह जल्दी से जल्दी असर भी करते हैं तो आज हम भगवान विष्णु का एक ब्रह्मांड मंत्र सुनाने जा रहे हैं अगर आप अपने जीवन में मात्र 21 बार भी इस मंत्र को सुन लेते हैं तो मान्यताओं के अनुसार रात में किसी भी समय आपको गुप्त धन का लाभ हो सकता है या हो सकता है आपके घर में कहीं स्वच्छ जगह पर पैसा प्रकट हो जाए तो देर ना कीजिए अभी सुनिए इस मंत्र को संपूर्ण की इक्कीस बार मम योगेश्वरम श्री लोक देवाय भगवते दयावंतो श्री वासुदेवाय धनं देहि च मार्मतां मम योगेश्वरं श्रीनारायणाय लोकदेवाय भगवते दयावन्तो श्रीवासुदेवाय धनं देहि च मार्मतां मम योगेश्वरं श्रीनारायणाय लोकदेवाय भगवते दयावन्तो श्रीवासुदेवाय धनं देहि च मार्मतां मम योगेश्वरं श्रीनारायणाय लोकदेवाय भगवते दयावन्तो श्रीवासुदेवाय धनं देहि च मार्मतां मम योगेश्वरं श्रीनारायणाय लोकदेवाय भगवते दयावन्तो श्रीवासुदेवाय धनं देहि च मार्मतां मम योगेश्वरं श्रीनारायणाय लोकदेवाय भगवते दयावन्तो श्रीवासुदेवाय धनं देहि च मार्मता मम योगेश्वरं श्रीनारायणाय लोकदेवाय भगवते दयावन्तो श्रीवासुदेवाय धनं देहि च मार्मतां मम योगे योगेश्वरं श्रीनारायणाय लोकदेवाय भगवते दयावन्तो श्रीवासुदेवाय धनं देहि च मार्मतां मम योगेश्वरं श्रीनारायणाय लोकदेवाय भगवते दयावन्तो श्रीवासुदेवाय धनं देहि च मार्मतां मम योगेश्वरं श्रीनारायणाय लोकदेवाय भगवते दयावन्तो श्रीवासुदेवाय धनं देहि च माता मम योगेश्वरं श्रीनारायणाय लोकदेवाय भगवते दयावन्तो श्रीवासुदेवाय धनं देहि च मातां मम योगेश्वरं श्रीनारायणाय लोकदेवाय भगवते दयावन्तो श्रीवासुदेवाय धनं देहि च मार्मतां मम योगेश्वरं श्रीनारायणाय लोकदेवाय भगवते दयावन्तो श्रीवासुदेवाय धनं देहि च मार्मता मम योगेश्वरं श्रीनारायणाय लोकदेवाय भगवते दयावन्तो श्रीवासुदेवाय धनं देहि च मार्मता मम योगेश्वरं श्रीनारायणाय लोकदेवाय भगवते दयावन्तो श्रीवासुदेवाय धनं देहि च मार्मतां मम योगेश्वरं श्रीनारायणाय लोकदेवाय भगवते दयावन्तो श्रीवासुदेवाय धनं देहि च मार्मतां मम योगेश्वरं श्रीनारायणाय लोकदेवाय भगवते दयावन्तो श्रीवासुदेवाय धनं देहि च मार्मतां मम योगेश्वरं श्रीनारायणाय लोकदेवाय भगवते दयावन्तो श्रीवासुदेवाय धनं देहि च मार्मता मम योगेश्वरं श्रीनारायणाय लोकदेवाय भगवते दयावन्तो श्रीवासुदेवाय धनं देहि च मार्मतां मम योगेश्वरं श्रीनारायणाय लोकदेवाय भगवते दयावन्तो श्रीवासुदेवाय धनं देहि च मार्मतां मम योगेश्वरं श्रीनारायणाय लोकदेवाय भगवते दयावन्तो श्रीवासुदेवाय धनं देहि च मार्मतां मम योगेश्वरं श्रीनारायणाय लोकदेवाय भगवते दयावन्तो श्रीवासुदेवाय धनं देहि च मार्मता मम योगेश्वरं श्रीनारायणाय लोकदेवाय भगवते दयावन्तु श्रीवासुदेवाय धनं देहि च मार्मता मम योगेश्वरं श्रीनारायणाय लोकदेवाय भगवते दयावन्तो श्रीवासुदेवाय धनं देहि च मार्मतां मम योगेश्वरं श्रीनारायणाय लोकदेवाय भगवते दयावन्तो श्रीवासुदेवाय धनं देहि च मार्मता मम योगेश्वरं श्रीनारायणाय लोकदेवाय भगवते दयावन्तो श्रीवासुदेवाय धनं देहि च मार्मता मम योगेश्वरं श्रीनारायणाय लोकदेवाय भगवते दयावन्तो श्रीवासुदेवाय धनं देहि च मार्मतां मम योगेश्वरं श्रीनारायणाय लोकदेवाय भगवते दयावन्तो श्रीवासुदेवाय धनं देहि च मार्मतां मम योगेश्वरं श्रीनारायणाय लोकदेवाय भगवते दयावन्तो श्रीवासुदेवाय धनं देहि च मार्मताम् मा